Welcome to learning the Bhagavad Gita, chapter 4, from text 1 to 14. Divya Gnan, Jai Shri Krishna Chaitanya, Prabhu Nityananda, Shri Advaita Gadadhar, Shivasadi Gaura Bhakta Vrinda. He Krishna Karuna Sindhu, Dinabandho Jagatpate, गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। श्रीमद् भगवद गीता ध्यान वंदन। ओम पार्थाय प्रतिबोधितं भगवता नारायणेन स्वयं व्यासेन ग्रथितं पुराण मुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनीं मम्ब त्वम् अनुसन्ददामि भगवद् गीते भवेद्वैषिणम्। दिव्य ज्ञान श्री भगवान उवाच इमं विवस्वते योगम् इमं विवस्वते योगम् इमं विवस्वते योगम् प्रोक्तवान् अहम् अव्ययम् प्रोक्तवान् अहम् अव्ययम् प्रोक्तवान् अहम् अव्ययम्। इमं विवस्वते योगम् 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 प्रोक्तवान् अहम् अव्ययम्। विवस्वान् मनवे प्राह विवस्वान् मनवे प्राह विवस्वान् मनवे प्राह विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् मनुरिक्ष्वा कवे ब्रवीत् मनुरिक्ष्वा कवे ब्रवीत्। विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत्। इमं विवस्वते योगम् प्रोक्तवान् अहम् अव्ययम्। विवस्वान् मनवे प्राह
मनुरिक्ष्वा कवे ब्रवीत। इमं विवस्वते योगम प्रोक्तवान अहम अव्ययम विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत। इमं विवस्वते योगम प्रोक्तवान अहम अव्ययम विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत। इमं विवस्वते योगम प्रोक्तवान अहम अव्ययम विवस्वान् मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत। वर्ष नंबर 2। एवं परंपरा प्राप्तम, एवं परंपरा प्राप्तम, एवं परंपरा प्राप्तम। इमं राजर्षयो विदुः, इमं राजर्षयो विदुः, इमं राजर्षयो विदुः। एवं परंपरा प्राप्तम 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 इमं राजर्षयो विदुः। सकाले नेह महता, सकाले नेह महता, सकाले नेह महता। योगो नस्तः परन्तप, योगो नस्तः परन्तप, योगो नस्तः परन्तप। सकाले नेह महता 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 योगो नस्तः परन्तप। एवं परंपरा प्राप्तम इमं राजर्षयो विदुः। सकाले नेह महता योगो नस्तः परन्तप। एवं परंपरा प्राप्तम इमं राजर्षयो विदुः। सकाले नेह महता योगो नस्तः परन्तप। एवं परंपरा प्राप्तम इमं राजर्षयो विदुः। सकाले नेह महता योगो नस्तः परन्तप। वर्ष नंबर 3, चैप्टर 4, वर्ष नंबर 3। स एवायं मया त्यज्य, स एवायं मया त्यज्य, स एवायं मया त्यज्य, स एवायं मया त्यज्य। योगः प्रोक्तः पुरातनः, योगः प्रोक्तः पुरातनः, योगः प्रोक्तः पुरातनः। स एवायं मया त्यज्य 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 योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति, भक्तोऽसि मे सखा चेति, भक्तोऽसि मे सखा चेति, भक्तोऽसि मे सखा चेति। रहस्यं हेतत् उत्तमम्, रहस्यं हेतत् उत्तमम्,
रहस्यम हेतत् उत्तमम्। भक्तोऽसि सखा चेति रहस्यम हेतत् उत्तमम्। भक्तोऽसि मे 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 सखा चेति रहस्यम हेतत् उत्तमम्। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यम हेतत् उत्तमम्। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यम हेतत् उत्तमम्। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यम हेतत् उत्तमम्। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सखा चेति रहस्यम हेतत् उत्तमम्। वर्स नंबर 4। अर्जुन उवाच अपरं भवतो जन्म परम अपरो भवतो जन्म अपरो भवतो जन्म अपरं भवतो जन्म परम जन्म विवस्वतः परम जन्म विवस्वतः परम जन्म विवस्वतः। अपरो अपरं भवतो जन्म परम जन्म विवस्वतः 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 अपरं भवतो जन्म परम जन्म विवस्वतः। कथम एतद् विजानीयाम् कथम एतद् विजानीयाम् कथम एतद् विजानीयाम् कथम एतद् विजानीयाम्। त्वम् आदौ प्रोक्तवानिति और त्वमादौ प्रोक्तवानिति त्वमादौ प्रोक्तवानिति त्वमादौ प्रोक्तवानिति। कथम एतद् विजानीयाम् त्वमादौ प्रोक्तवानिति कथम एतद् विजानीयाम् त्वमादौ प्रोक्तवानिति। कथम एतद् विजानीयाम् त्वमादौ प्रोक्तवानिति कथम एतद् विजानीयाम् त्वमादौ प्रोक्तवानिति कथम एतद् विजानीयाम् त्वमादौ प्रोक्तवानिति। अपरं भवतो जन्म परम जन्म विवस्वतः कथम एतद् विजानीयाम् त्वमादौ प्रोक्तवानिति। अपरं भवतो जन्म परम जन्म विवस्वतः कथमेतद् विजानीयाम् त्वमादौ प्रोक्तवानिति। अपरं भवतो जन्म परम जन्म विवस्वतः कथमेतद् विजानीयाम् त्वमादौ प्रोक्तवानिति। अपरं भवतो जन्म परम जन्म विवस्वतः कथमेतद् विजानीयाम् त्वमादौ प्रोक्तवानिति। वर्स नंबर 5। श्री भगवान उवाच बहूनि मे व्यतीतानि बहूनि मे व्यतीतानि बहूनि मे व्यतीतानि
बहूनि मे व्यतीतानि जन्मानि तव चार्जुन जन्मानि तव चार्जुन जन्मानि तव चार्जुन जन्मानि तव चार्जुन बहूनि मे व्यतीतानि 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 जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि तान्यहं वेद सर्वाणि तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप न त्वं वेत्त परन्तप न त्वं वेत्त परन्तप तान्यहं वेद सर्वाणि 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 न त्वं वेत्त परन्तप बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्त परन्तप Verse number 6, chapter 4, verse number 6. अजोपि सन अव्यय आत्मा अजोपि सन अव्यय आत्मा अजोपि सन अव्यय आत्मा भूतानामीश्वरोऽपि सन् भूतानामीश्वरोऽपि सन् भूतानामीश्वरोऽपि सन् भूतानामीश्वरोऽपि सन् अजोपि सन् अव्यय आत्मा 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 भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय प्रकृतिं स्वामधिष्ठाय प्रकृतिं स्वामधिष्ठाय प्रकृतिं स्वामधिष्ठाय संभवाम्यात्ममायया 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 प्रकृतिं स्वामधिष्ठाय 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 संभवाम्यात्ममायया अजोपि सन् अव्यय आत्मा भूतानामीश्वरोऽपि सन्
प्रकृतिं स्वामधिष्ठाय संभवाम्यात्म मायया अजोपि सन् अव्यय आत्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय संभवाम्यात्म मायया अजोपि सन् अव्यय आत्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय संभवाम्यात्म मायया अजोपि सन् अव्यय आत्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय संभवाम्यात्म मायया. Verse number 7, chapter 4, text number 7. यदा यदा हि धर्मस्य यदा यदा हि धर्मस्य यदा यदा हि धर्मस्य यदा यदा हि धर्मस्य ग्लानिर्भवति भारत ग्लानिर्भवति भारत ग्लानिर्भवति भारत ग्लानिर्भवति भारत यदा यदा हि धर्मस्य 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 ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य अभ्युत्थानम् अधर्मस्य अभ्युत्थानम् अधर्मस्य अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् तदात्मानं सृजाम्यहम् तदात्मानं सृजाम्यहम् तदात्मानं सृजाम्यहम् अभ्युत्थानम् अधर्मस्य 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 तदात्मानं सृजाम्यहम् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्. Chapter 4, text number 8. परित्राणाय साधूनां परित्राणाय साधूनां परित्राणाय साधूनां परित्राणाय साधूनां विनाशाय च दुष्कृतां विनाशाय च दुष्कृतां विनाशाय च दुष्कृतां विनाशाय च दुष्कृतां परित्राणाय साधूनां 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 विनाशाय च दुष्कृतां परित्राणाय साधूनां
विनाशाय च दुष्कृताम्। धर्म संस्थापनार्थाय, धर्म संस्थापनार्थाय, धर्म संस्थापनार्थाय, धर्म संस्थापनार्थाय संभवामि युगे युगे, संभवामि युगे युगे, संभवामि युगे युगे। धर्म संस्थापनार्थाय संभवामि युगे युगे, धर्म संस्थापनार्थाय संभवामि युगे युगे। धर्म संस्थापनार्थाय संभवामि युगे युगे, धर्म संस्थापनार्थाय संभवामि युगे युगे, धर्म संस्थापनार्थाय संभवामि युगे युगे, धर्म संस्थापनार्थाय संभवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृताम्, धर्म संस्थापनार्थाय संभवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृताम्, धर्म संस्थापनार्थाय संभवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृताम्, धर्म संस्थापनार्थाय संभवामि युगे युगे। परित्राणाय साधूनां विनाशाय च दुष्कृताम्, धर्म संस्थापनार्थाय संभवामि युगे युगे। Chapter 4, text number 9. जन्म कर्म च मे दिव्यम, जन्म कर्म च मे दिव्यम, जन्म कर्म च मे दिव्यम, जन्म कर्म च मे दिव्यम। एवं यो वेत्ति तत्त्वतः, एवं यो वेत्ति तत्त्वतः, एवं यो वेत्ति तत्त्वतः, एवं यो वेत्ति तत्त्वतः। जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म, त्यक्त्वा देहं पुनर्जन्म, त्यक्त्वा देहं पुनर्जन्म। नैति मामेति सोऽर्जुन, नैति मामेति सोऽर्जुन, नैति मामेति सोऽर्जुन, नैति मामेति सोऽर्जुन। त्यक्त्वा देहं पुनर्जन्म, नैति मामेति सोऽर्जुन, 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 त्यक्त्वा देहं पुनर्जन्म, नैति मामेति सोऽर्जुन। जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, त्यक्त्वा देहं पुनर्जन्म, नैति मामेति सोऽर्जुन। जन्म कर्म च मे दिव्यम, एवं यो वेत्ति तत्त्वतः, त्यक्त्वा देहं पुनर्जन्म, नैति मामेति सोऽर्जुन।
जन्म कर्म च मे दिव्यम एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन जन्म कर्म च मे दिव्यम एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। Chapter 4, text number 10. वीतराग भय क्रोधा, वीतराग भय क्रोधा, वीतराग भय क्रोधा, वीतराग भय क्रोधा। मन्मया मामुपाश्रिताः, मन्मया मामुपाश्रिताः, मन्मया मामुपाश्रिताः, मन्मया मामुपाश्रिताः। वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, वीतराग भय क्रोधा मन्मया मामुपाश्रिताः। वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, वीतराग भय क्रोधा मन्मया मामुपाश्रिताः। बहवो ज्ञान तपसा, बहवो ज्ञान तपसा, बहवो ज्ञान तपसा, बहवो ज्ञान तपसा, बहवो ज्ञान तपसा। पूता मद्भाव मागताः, पूता मद्भाव मागताः, पूता मद्भाव मागताः, पूता मद्भाव मागताः। बहवो ज्ञान तपसा पूता मद्भाव मागताः, बहवो ज्ञान तपसा पूता मद्भाव मागताः। बहवो ज्ञान तपसा पूता मद्भाव मागताः, बहवो ज्ञान तपसा पूता मद्भाव मागताः, बहवो ज्ञान तपसा पूता मद्भाव मागताः। वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, बहवो ज्ञान तपसा पूता मद्भाव मागताः। वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, बहवो ज्ञान तपसा पूता मद्भाव मागताः। वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, बहवो ज्ञान तपसा पूता मद्भाव मागताः। वीतराग भय क्रोधा मन्मया मामुपाश्रिताः, बहवो ज्ञान तपसा पूता मद्भाव मागताः। Chapter 4, text number 11. ये यता मां प्रपद्यन्ते, ये यता मां प्रपद्यन्ते, ये यता मां प्रपद्यन्ते, ये यता मां प्रपद्यन्ते। तांस्तथैव भजाम्यहम्, तांस्तथैव भजाम्यहम्, तांस्तथैव भजाम्यहम्, तांस्तथैव भजाम्यहम्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्, ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्, ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्, ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्, ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्,
ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम्। ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते, मम वर्त्मानुवर्तन्ते, मम वर्त्मानुवर्तन्ते, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः, मनुष्याः पार्थ सर्वशः, मनुष्याः पार्थ सर्वशः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। Chapter 4, text number 12. कांक्षन्तः कर्मणां सिद्धिं, कांक्षन्तः कर्मणां सिद्धिं, कांक्षन्तः कर्मणां सिद्धिं, कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः, यजन्त इह देवताः, यजन्त इह देवताः। कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः, कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः, कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः, कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः, कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके, क्षिप्रं हि मानुषे लोके, क्षिप्रं हि मानुषे लोके, क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा, सिद्धिर्भवति कर्मजा, सिद्धिर्भवति कर्मजा, सिद्धिर्भवति कर्मजा। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा, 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 क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः, क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः, क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। कांक्षन्तः कर्मणां सिद्धिं
यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। Chapter 4, text number 13. चातुर्वर्ण्यं मया सृष्टं, चातुर्वर्ण्यं मया सृष्टं, चातुर्वर्ण्यं मया सृष्टं, चातुर्वर्ण्यं मया सृष्टं। गुणकर्म विभागसः, गुणकर्म विभागसः, गुणकर्म विभागसः, गुणकर्म विभागसः। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः, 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 चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः। तस्य कर्तारपि ममां, तस्य कर्तारपि मां, तस्य कर्तारम् अपि मां, तस्य कर्तारम् अपि मां, तस्य कर्तारम् अपि मां, तस्य कर्तारम् अपि मां। विद्यकर्तारम् अव्ययम्, विद्यकर्तारम् अव्ययम्, विद्यकर्तारम् अव्ययम्, विद्यकर्तारम् अव्ययम्। तस्य कर्तारम् अपि मां, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्। तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागसः, तस्य कर्तारम् अपि मां, विद्यकर्तारम् अव्ययम्। Chapter 4, text number 14. न मां कर्माणि लिम्पन्ति, न मां कर्माणि लिम्पन्ति, न मां कर्माणि लिम्पन्ति, न मां कर्माणि लिम्पन्ति। न मे कर्म फले स्पृहा, न मे कर्म फले स्पृहा, न मे कर्म फले स्पृहा। न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा, न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा, न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा, न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा, न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा, न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा, न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा, न मां कर्माणि लिम्पन्ति, न मे कर्म फले स्पृहा।
इति मां यो विजानाति, इति मां यो विजानाति, इति मां यो विजानाति, इति मां यो विजानाति। कर्मभिर्न सबध्यते, कर्मभिर्न सबध्यते, कर्मभिर्न सबध्यते, कर्मभिर्न सबध्यते। इति मां यो विजानाति कर्मभिर्न सबध्यते, इति मां यो विजानाति कर्मभिर्न सबध्यते। इति मां यो विजानाति कर्मभिर्न सबध्यते, इति मां यो विजानाति कर्मभिर्न सबध्यते, इति मां यो विजानाति कर्मभिर्न सबध्यते। न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा, इति मां यो विजानाति कर्मभिर्न सबध्यते। न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा, इति मां यो विजानाति कर्मभिर्न सबध्यते। न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा, इति मां यो विजानाति कर्मभिर्न सबध्यते। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे।